क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसंवत्सरूपा त्वां सर्वेषां सर्वरूपिणी राशेश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यं विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलं वराम् अपुत्रो लभते पुत्रं वैष्णवीं चिरजीवनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् इति सर्वदेवाकृतलक्ष्मीस्तोत्रं सम्पूर्णम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं
मृततुल्यं च निष्फलम् सर्वसंवत्सरूपा त्वां सर्वेषां सर्वरूपिणी राशेश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यं विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलं वराम् अपुत्रो लभते पुत्रं वैष्णवीं चिरजीवनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् इति सर्वदेवाकृतलक्ष्मीस्तोत्रं सम्पूर्णम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसंवत्सरूपा त्वां सर्वेषां सर्वरूपिणी राशेश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका
स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यं विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलं वराम् अपुत्रो लभते पुत्रं वैष्णवीं चिरजीवनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् इति सर्वदेवाकृतलक्ष्मीस्तोत्रं सम्पूर्णम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसंवत्सरूपा त्वां सर्वेषां सर्वरूपिणी राशेश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं
गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शृङ्गे च सुन्दरी पद्मावती पद्मवने मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यं विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलं वराम् अपुत्रो लभते पुत्रं वैष्णवीं चिरजीवनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् इति सर्वदेवाकृतलक्ष्मीस्तोत्रं सम्पूर्णम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसंवत्सरूपा त्वां सर्वेषां सर्वरूपिणी राशेश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शृङ्गे च सुन्दरी
पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यं विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलं वराम् अपुत्रो लभते पुत्रं वैष्णवीं चिरजीवनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् इति सर्वदेवाकृतलक्ष्मीस्तोत्रं सम्पूर्णम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसंवत्सरूपा त्वां सर्वेषां सर्वरूपिणी राशेश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे
इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यं विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलं वराम् अपुत्रो लभते पुत्रं वैष्णवीं चिरजीवनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेते श्रियं हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् इति सर्वदेवाकृतलक्ष्मीस्तोत्रं सम्पूर्णम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसंवत्सरूपा त्वां सर्वेषां सर्वरूपिणी राशेश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम्
अभार्यो लभते भार्यं विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलं वराम् अपुत्रो लभते पुत्रं वैष्णवीं चिरजीवनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् इति सर्वदेवाकृतलक्ष्मीस्तोत्रं सम्पूर्णम्। क्षमस्व भगवत्यम्बा क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसंवत्सरूपा त्वां सर्वेषां सर्वरूपिणी राशेश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यं विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलं वराम् अपुत्रो लभते पुत्रं वैष्णवीं चिरजीवनम्।
परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् इति सर्वदेवाकृतलक्ष्मीस्तोत्रं सम्पूर्णम्।